श्री पंचायुध सोस्त्रम् स्फुरत् सहस्रार शिखादि तीव्रम् सुदर्शनं भास्करकोटितुल्यम् सुरत्विषां प्राणविनाशि विष्णो चक्रं सदाहं चरणं प्रपद्ये विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्धानवदर्भगन्ता तं पाञ्चजन्यं शशिकोटिसुप्रं संगं सदाहं चरणं प्रपद्ये हिरण्मये मेरुसमानसारां कौमोदकीं दैत्यकुलैर्गगन्त्रीं वैकुण्ठवामाक्र कराक्रं पृष्ठां कदां सदाहं चरणं प्रपद्ये यज्ञानिनाथ स्वरणासुराणां सेधांसि निर्मुक्तभयानि सत्यः भवन्ते दैत्यासनिभानवर्षै सारंगं सदाहं चरणं प्रपद्ये रक्षोचुराणां कठिनोग्रगण्डच्छेतक्षरक्षोणिततिक्तसारं तं नन्दकं नामकरे प्रदीप्तं खड्गं सदाहं चरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सत्यः भावानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यत्रुच्च या वत्सु महाभयेषु पठेत्विदं सोऽस्त्र मनाकुलात्मा सुखी भवति तत्कृत सर्वरक्षः यच्चक्रसङ्गं गदगड्गसाङ्कीर्णं पीताम्बरं कौस्तुभवत्सलाचिन्तितम् श्रियासमेतोज्ज्वलशोभिताङ्कं विष्णुं सदाहं चरणं प्रपद्ये जले रक्षतु वराहः स्थले रक्षतु वामनः अडव्यां नारसिंहस्य सर्वतः पादुकेशवः इति पञ्चायुधसोस्त्रं सम्पूर्णम्।